सर्वेष्टप्रदं गजाननस्तोत्रम् श्री गणेशाय नमः। कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णुरूपाय नेतिधारिणां शङ्कराय च सर्वेषां संयोगे गणपायते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लम्बोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषामभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणामयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वं प्रणमाम्यहम्। ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तमा। श्रीगणेश उवाच त्वया कृतं मदेयं यत् स्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाच त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां। त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वं स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजानन उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यते। तव पुत्रो भविष्यामि गणासुरवधाय च। एवमुक्त्वन्तर्ददेशौ ढोण्डिराजः प्रतापवान् मुनिस्तं हृदि सञ्चिन्त्य श्वासमस्थो बभूवः। इति श्रीमुद्गलपुराणे कपिलमुनिप्रोक्तं गजाननस्तोत्रं समाप्तम्।